ओम मुनित्रयं नमस्कृत्य तुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। वयं गतपाठे यद्यत् पठितवन्तः तदेकवारं स्मरामः। वैयाकरणसिद्धान्तकौमुदी इत्यस्य ग्रन्थस्य अस्माभिः आरम्भः कृतः। एतं ग्रन्थं वयं बालमनोरमा इत्याख्यां व्याख्यां पुरस्कृत्य पठन्तः स्मः। गतपाठः प्रथमः पाठः अस्य प्रवृत्तः। तत्र अस्माभिः सामान्येन मङ्गलाचरणश्लोकः पठितः। टीकाकर्तुः मङ्गलाचरणं पठितं। तत्र मङ्गलाचरणसम्बद्धः एव विचारः अस्माभिः तत्र कश्चन कृतः, कश्चन करिष्यमाणः च वर्तते। तत्र वैयाकरणसिद्धान्तकौमुदी इति पदस्य विग्रहः दृष्टः। व्याकरणं नाम किं, वैयाकरणाः नाम के इति सामान्येन व्युत्पत्तिं पुरस्कृत्य अस्माभिः सः विचारः दृष्टः। तत्र अयं ग्रन्थः कौमुदीरूपः इति काचित् चर्चा अस्ति क्रियमाणा। कौमुदी नाम चन्द्रिका। तर्हि तस्मिन् सन्दर्भे एव तत्र चन्द्रिकायाः गुणाः आदौ उक्ताः। नाम चन्द्रिकायाः अत्र यद्रूपं वर्तते अथवा यद्यत् चन्द्रिकाद्वारा प्राप्यते तत्तत् सर्वम् अत्रापि वर्तते खलु। नाम अनया कौमुद्या नाम एतेन ग्रन्थेन अपि प्राप्यते यद्यद् चन्द्रिकया प्राप्यते। अतः आदौ चन्द्रिकायाः गुणाः उक्ताः। कथमुक्ताः तत्र पश्यन्तु व्याख्यायां। चन्द्रिका हि तमो निरस्यति, भावान् सुखं प्रकाशयति, दिनकरकिरणसम्पर्कजनितं सन्तापम् अपगमयति इति एते विषयाः तत्र कौमुदीविषये नाम चन्द्रिका इति या वर्तते, या गगने भवति, यस्याः प्रकाशः लभ्यते, या अन्धकारस्य निवारणं करोति, सुखपूर्वकं सर्वान् भावान् प्रकाशयति, सूर्यस्य किरणैः यः आदिनम् अस्माकं प्राणिनां शरीरे सन्तापः यः जातः भवति तं सन्तापं च अपगमयति, अपसारयति। अपगमयति नाम तस्य सन्तापस्य अपगमनं करोति। तादृशी एषा तादृशी यथा चन्द्रिका भवति तथैव एषा अपि चन्द्रिका अस्ति। एषा चन्द्रिका नाम एषा कौमुदी। एषा कौमुदी नाम एषः ग्रन्थः, वैयाकरणसिद्धान्तकौमुदी इत्याख्यः ग्रन्थः। तर्हि तत्र कथम् एषः ग्रन्थः चन्द्रिकावत् तत्तत् सर्वं करोति, यथा यथा चन्द्रिका करोति तद् अग्रे कथयति। पश्यन्तु। एवम् इयमपि, इयं नाम एषा कौमुदी अपि ग्रन्थरूपवाक्यावलिः नाम एषा या कौमुदी ग्रन्थः यः वर्तते सः ग्रन्थः ग्रन्थरूपवाक्यावलिरूपः वर्तते। नाम तत्र ग्रन्थरूपवाक्यावलिः या वर्तते अस्मिन् ग्रन्थे, अथवा ग्रन्थं वस्तुतः ग्रन्थः नाम कथं जायते, तत्र वाक्यानि ग्रथ्यन्ते, अत्र वाक्यानां ग्रथनं क्रियते। नाम वाक्यानि उपनिबद्धानि वर्तन्ते। वाक्यानां काचित् आवलिः एव अत्र वर्तते। आवलिः नाम दीर्घा पङ्क्तिः। तया आवल्या सह तस्याः चन्द्रिकायाः अत्र तुलना कृता वर्तते। अतः ग्रन्थरूपवाक्यावलिः नाम एषः ग्रन्थः सिद्धान्तकौमुदी, वैयाकरणसिद्धान्तकौमुदी इत्याख्यः ग्रन्थः अज्ञानात्मकं तमो निरस्यति। नाम तत्र व्याकरणस्य ज्ञानेन
ज्ञानोत्पत्तिः जायते। व्याकरणं स्वयमेव एकं ज्ञानस्य स्वरूपं वर्तते। अतः व्याकरणं पठनीयं चेत् अयं ग्रन्थः पठनीयः। अस्य ग्रन्थस्य पठनेन तत्र अस्माकम् अज्ञानं यद्वर्तते अन्तः तस्य निवारणं भवति। कुतः? तत्र शब्दज्ञानं भवति। अखिलस्य शब्दस्य राशेः यदा ज्ञानम् अन्तः प्रविशति तदा वयं सच्छास्त्राणाम् अध्ययने अपि स्वकीयां प्रवृत्तिं कर्तुं शक्नुमः, अन्यथा न भवति। अतः ग्रन्थरूपवाक्यावलिः अज्ञानात्मकं तमः निरस्यति। नाम अज्ञानात्मकः यः वर्तते अन्धकारः तस्य निरसनम् अर्थात् तस्य नाशं करोति, निवारणं करोति इति। इयं का वैयाकरणसिद्धान्तकौमुदी इति। अग्रे कथयति, यथा सा चन्द्रिका, तस्याः चन्द्रिकायाः विषये अपि पूर्वमेवमेव उक्तं खलु, चन्द्रिका हि तमो निरस्यति। अतः एषा चन्द्रिका अपि, नाम वैयाकरणसिद्धान्तकौमुदी इत्याख्या चन्द्रिका अपि अज्ञानात्मकम् अन्धकारं निरस्यति। पुनः तस्याः चन्द्रिकायाः विषये किम् उक्तं गतपङ्क्तौ भवन्तः पश्यन्तु, भावान् सुखं प्रकाशयति इत्युक्तं खलु। सा भावान् सुखं प्रकाशयति। एषा कौमुदी किं करोति? अग्रे पश्यन्तु, मुनित्रयग्रन्थभावान् अनायासं प्रकाशयति। एषा कौमुदी तत् करोति। नाम त्रयः ये मुनयः वर्तन्ते तेषां ये ग्रन्थाः वर्तन्ते, पाणिन्याचार्यस्य ग्रन्थाः, वार्तिककारस्य वार्तिकपरः ग्रन्थः, महाभाष्यकारस्य च तत्र महाभाष्याख्यं पुस्तकम् अथवा महाग्रन्थः महाभाष्याख्यः, तत्र विद्यमानाः सन्ति ये भावाः, नाम विचाराः, तान् भावान् तान् विचारान् अनायासं प्रकाशयति। नाम आयासं विना प्रकाशयति, अनायासं विना तेषां भावानां तेषां सिद्धान्तानाम् अर्थबोधं कारयति। एषा वैयाकरणसिद्धान्तकौमुदी इत्यर्थः। एवं खलु। अग्रे कथयति, अपि च सा कौमुदी किं करोति? पूर्वं किमुक्तं, दिनकरकिरणसम्पर्कजनितं सन्तापम् अपगमयति। नाम सूर्यस्य प्रकाशेन अन्तः यः तत्र सन्तापः उत्पन्नः भवति अस्माकं चित्ते वा शरीरे वा, तस्य निवारणं सा रात्रौ विद्यमाना चन्द्रिका करोति। एषा कीदृशं सन्तापम् अपकरोति वैयाकरणसिद्धान्तकौमुदी इति चेत् तदग्रे उच्यते, अतिविस्तृतदुरूहभाष्यकैयटादि महाग्रन्थपरिशीलनजनितं चित्तसन्तापञ्च शमयति इति। खलु। नाम अतिविस्तृत दुरूहभाष्यकैयटादिमहाग्रन्थपरिशीलनजनितं, नाम अतिविस्तृताः वर्तन्ते ये महाभाष्यादयो ग्रन्थाः व्याकरणस्य, अपि च दुरूहाः वर्तन्ते, नाम दुश्शकतया तेषाम् ऊहः कर्तव्यः भवति। ततः परम् अतीव गभीरं चिन्तनं कृत्वा तत्र कश्चन सिद्धान्तः ज्ञातः भवति तेषां ग्रन्थानाम् अध्ययनेन। पुनः तत्र महाभाष्ये कैयटस्य व्याख्यानं, कैयटं विना तु महाभाष्यम् अवगन्तुमेव न शक्यते। अतः कैयटादि महाग्रन्थपरिशीलनजनितं, यः तस्य समग्रस्य महाभाष्यस्य परिशीलनं कृतवान् भवति यः जनः, तस्मिन् यज्जनितं भवति किं? चित्तसन्तापं। नाम समग्रं महाभाष्यम् अधीतं, समग्रः कैयटः ज्ञातः, तथापि तत्र सिद्धान्ते स्पष्टता इतोपि न जाता वर्तते इति चेत् तादृशचित्तसन्तापस्य निवारणं करोति एषा कौमुदी। कथयति अग्रे, चित्तसन्तापं च शमयति। यथा लोके विद्यमाना अथवा आकाशे विद्यमाना चन्द्रिका दिनकरकिरणसम्पर्कजनितं सन्तापम् अपगमयति, तद्वद् एषा वैयाकरणसिद्धान्तकौमुदी तत्र अतिविस्तृतदुरूहभाष्ये कैयटादिग्रन्थपरिशीलनजनितं चित्तसन्तापं शमयति। तेषां तस्य सन्तापस्य निवारणम् एषा करोति इति अग्रे कथयति। इति अत्यन्तसादृश्यात् युज्यते चन्द्रिका तादात्म्य अध्यवसायः इति।
अतः एवं रीत्या उभयोः अपि कौमुद्योः अथवा उभयोः अपि चन्द्रिकयोः वर्तते किञ्चन सादृश्यम्। अतः तत् सादृश्यं पुरस्कृत्य प्रकृते चन्द्रिकया सह नाम अस्याः कौमुद्याः नाम वैयाकरणसिद्धान्तकौमुदी इत्याख्यायाः कौमुद्याः गगने विद्यमानया कौमुद्यया सह तादात्म्यस्य नाम तत्र सादृश्यस्य अथवा तादृप्यस्य अध्यवसायः युज्यते। अध्यवसायः नाम इदम् एवमेव इति यः निश्चयः सः अध्यवसायः इत्युच्यते। अतः अयं ग्रन्थः अपि कौमुदीसदृशः एव कौमुदीतुल्यः एव चन्द्रिकावदेव एषः अपि तत्र भावान् प्रकाशयति, तमसः निरसनं करोति, सन्तापं च अपगमयति, सन्तापं शमयति। अतः इति कृत्वा तत्र कौमुद्या सह गगने विद्यमानया कौमुद्या अस्याः तुलना अथवा उपमा कृता वर्तते इत्यर्थः। समीचीनम्। इति वैयाकरणसिद्धान्तकौमुदी इति एतावतः पदस्य अर्थः उक्तः। इयम् इति तु पूर्वम् आरब्धवान् एव अस्ति, उक्तवान् आसीत् खलु ग्रन्थकर्ता। इयम् इति इयम् इत्यतः आरब्धवान् अस्ति अन्वयं कर्तुम्। इयं वैयाकरणसिद्धान्तकौमुदी। एतावता इयम् इत्यस्य पदस्य वैयाकरणसिद्धान्तकौमुदी इति समस्तपदस्य च एतावता अर्थविवरणं कृतवान् व्याख्याता। समीचीनम्। इदानीं तत्र क्रियापदम् अस्ति। क्व? कारिकायां नाम श्लोके किं क्रियापदं तद्? विरच्यते इति कथयति, तस्य अर्थं कथयति। विरच्यते क्रियते इति। तत्र वि उपसर्गपूर्वक रच इति धातोः कर्मणि लट्लकारः वर्तते। विरच्यते इति क्रियापदं भवति। तस्य रूपसिद्धिं वयं विस्तरेण अस्य ग्रन्थस्य तिङन्तप्रकरणे अग्रे पठिष्यामः। अतः विरच्यते अर्थात् क्रियते इति तस्य अर्थः भवति। नाम इयं वैयाकरणसिद्धान्तकौमुदी क्रियते, मया क्रियते। मया नाम भट्टोजिदीक्षितेन क्रियते। सः तु अत्र अध्याहार्यः, तस्य अध्याहारः अत्र कर्तव्यः। तर्हि अत्र विरच्यते इत्यत्र वर्तमानकालः प्रयुक्तः वर्तते। अतः कथयति वर्तमानसामीप्यात् वर्तमानव्यपदेशः इति। नाम विरचनं तु करिष्यमाणं वर्तते, करिष्यते। एतावता तु मङ्गलाचरणमेव कृतं वर्तते। अग्रे अय्युण् ऋल् एयोङ् अय्यौ च हलन्त्यम् इत्यादि सर्वं लेखिष्यामि अग्रे। परन्तु यद् अग्रे लेखनं जायमानम् अस्ति तद् वर्तमानस्य समीपे एव अस्ति। वर्तमाने तु मङ्गलाचरणं जायमानम् अस्ति वा अथवा सः कृतवान् अधुनैव। ततः अग्रे यत् तेन लेखिष्यते, यत् करिष्यते, यः ग्रन्थः करिष्यमाणः प्रकृते वर्तते लेखकेन, सः अग्रे लिख्यमानः ग्रन्थः अस्य वर्तमानस्य नाम मङ्गलाचरणसमये जायमानः अस्ति यः वर्तमानः, तद्वर्तमानसमयस्य समीपवर्ती कालः अस्ति इति कृत्वा तस्मिन् समीपवर्तिनि काले अपि वर्तमानकालस्य व्यपदेशः क्रियते। व्यपदेशः नाम अध्यारोपः क्रियते। यद्यपि सः सः वर्तमानकालः नास्ति। यः ग्रन्थः अग्रे लेखिष्यते अग्रिमम् एव अथ संज्ञाप्रकरणम् इति अग्रिमम् एव पदद्वयं यद् लेखनीयं वर्तते तत्तु भविष्यकाले एव वर्तते। तत् सद्यः न सम्पन्नं वर्तते, सद्यः तु वर्तमानः एव प्रचलति। तथापि सः भविष्यकाले नाम तद्वाक्यं यद् भविष्यकाले लेखिष्यते तद्वाक्यं वर्तमानकालस्य अस्य समीपे एव वर्तते। अतः तस्मिन् समीपस्थे भविष्ये अपि वर्तमानकालस्य व्यपदेशः क्रियते। नाम सः अस्ति भविष्यत्कालः, परन्तु तस्मिन् भविष्यति वर्तमानकालवत् व्यवहारः क्रियते इति सः व्यपदेशः भवति। यः यथा न भवति तस्य तथात्वेन
करणं व्यपदेशः इत्युच्यते। तद्विषये वयं विस्तरेण अग्रे अस्मिन् व्याकरणशास्त्रे पठिष्यामः। अस्मिन् विषये एकं सूत्रमपि अस्माभिः अग्रे पठिष्यते। वर्तमानसामीप्ये वर्तमानवद्वा इति लकारार्थप्रकरणे वयं तत् सूत्रविषये विस्तरेण पठिष्यामः। तत्रैव अस्माभिः अवलोकयिष्यते। भवतु। अग्रे किं कथयति चेत् किं कृत्वा इत्यत आह। वस्तुतः श्लोकस्य अन्वयमेव कुर्वन् अस्ति व्याख्याता। अतः अन्वयबुद्धिं कृत्वा अस्माभिः अत्र व्याख्या पठनीया, व्याख्या अवगन्तव्या च। एतावता किमुक्तम्? इयं वैयाकरणसिद्धान्तकौमुदी विरच्यते इति उक्तम् एतावता। ततः अग्रे पृच्छति किं कृत्वा विरच्यते नाम अन्वयबोधं कारयन् अस्ति कः? व्याख्याता। किं कृत्वा इत्यत आह मुनित्रयं नमस्कृत्य इति मूले उक्तं खलु। मुनित्रयं नमस्कृत्य नाम मुनित्रयं नमस्कृत्य इयं वैयाकरणसिद्धान्तकौमुदी विरच्यते इति अर्थः। समीचीनं। तत्र मुनित्रयम् इति पदविषये आदौ चर्चा करिष्यते। कथयति त्रयः अवयवाः अस्य समुदायस्य त्रयं त्र्यवयवकसमुदायः इति। पुनः पठन्तु। त्रयः अवयवाः अस्य समुदायस्य नाम यस्य समुदायस्य त्रयः अवयवाः भवन्ति। अवयवः अवयवी च अनयोः भेदः भवतां स्पष्टः स्यात् इति चिन्तयामि। यथा अस्माकं शरीरम् अस्ति, इदं समग्रमपि शरीरं तत्र पादतलादारभ्य शिरोभागं यावत् अवयवी भवति। अवयवाः सन्ति अस्मिन् अथवा अस्य इति अवयवी। अतः शरीरम् अवयवी भवति। शरीरे विद्यमाना काचित् अङ्गुलिः सः अवयवः भवति। नेत्रम् अवयवः भवति। जानु अवयवः नाम किमपि एकम् अङ्गम् अथवा अङ्गानि अवयवशब्देन व्यवह्रियन्ते। समग्रं तत्र अङ्गानां समुदायं वयम् अवयवी इति शब्देन व्यवहरामः। अतः पश्यन्तु, तां दृष्टिं कृत्वा अत्र मुनित्रयम् इत्यस्य विषये यदग्रे उच्यमानं वर्तते तद् अवगन्तुं प्रयासं कुर्वन्तु। त्रयः अवयवाः अस्य समुदायस्य इति त्रयम् इत्यस्य शब्दस्य आदौ अर्थं केवलं बोधयन् अस्ति। पङ्क्तेः अर्थः ध्यानेन श्रोतव्यः। त्रयम् इत्यस्य कः अर्थः? त्रयः अवयवाः अस्य समुदायस्य इति अर्थः कस्य? त्रयम् इत्यस्य। अग्रे कथयति, इतोपि अर्थस्पष्टतां कुर्वन् कथयति, त्र्यवयवकसमुदायः नाम तादृशः यः समुदायः यः त्र्यवयवकः भवति। नाम त्रयः अवयवाः यस्य समुदायस्य सः समुदायः त्र्यवयवकः अस्ति इति। तस्य कथनाय वयं त्रयम् इति क्रियापदस्य प्रयोगं कुर्मः। एवं खलु? तर्हि तत्र कथयति त्रयम् इत्यस्य रूपसिद्धिः कथं? कथयति संख्याया अवयवे तयप् इति तयप् तद्धितः नाम अवयवार्थे संख्यावाचकात् शब्दात् तयप् इति प्रत्ययः पठ्यते। तं प्रत्ययं वयं तद्धितप्रकरणे विस्तरेण पठिष्यामः। त्रय इत्यत्र त्रि इति शब्दात् तयप् इति प्रत्ययः भवति। कस्मिन् अर्थे? अवयवार्थे। अतः एव तादृशः विग्रहः लब्धः। कः? त्रयः अवयवाः अस्य समुदायस्य इति। अवयवाः, त्रयः अवयवाः इत्येतादृशः विग्रहः अतः एव लब्धः। एवं खलु? अग्रे उच्यते द्वित्रिभ्यां तयस्या यज्वा इति तयस्या यजादेशः। द्वित्रिभ्यां तयस्या यज्वा इत्यनेन सूत्रेण यः तयप् इति प्रत्ययः विहितः, तयप् इत्यस्य तय इति अवशिष्यते, तस्य स्थाने अयच् इति आदेशः भवति। एवं खलु? अतः त्रि अय इति जातं। मेलनेन त्रि अय तत्र
त्रि इति यः शब्दः वर्तते तस्मिन् विद्यमानः यः इकारः वर्तते तस्य इकारस्य लोपः भवति तृ अय इति अवशिष्यते मेलनेन त्रय इति रूपसिद्धिः भवति। सा रूपसिद्धिः विस्तरेण अग्रे पठिष्यते, परन्तु तत्र तत्र यथा यथा चर्चा भविष्यति तथा तथा अहं श्रोतॄणां सारल्याय तत्र किञ्चित् सूक्ष्मतया अपि तस्य रूपसिद्धिविषये कथयन् भविष्यामि, अपेक्षानुसारमेव भवतु। तस्य क्वचित् अग्रे निश्चयेन प्रयोजनं भवति। अतः सर्वोऽपि अंशः जागरूकतया अस्माभिः श्रोतव्यः, बुद्धौ तस्य अवधारणाय च प्रयत्नः कर्तव्यः। भवतु नाम तत्र कथयति, समासं कथयति, नाम मुनित्रयम् इत्यत्र कः समासः? त्रय इति शब्दः अस्माभिः निर्मितः, त्रयम् इत्यस्य सिद्धिः कृता। त्रयशब्दात् पुनः सुप्रत्ययः आगच्छति, तस्य स्थाने अम् पूर्वरूपादिकं कृत्वा त्रयम् इति सिद्ध्यति। अतः तत्र समासः क्रियते। मुनित्रयम् इत्यत्र समासः उच्यते अग्रे। मुनीनां त्रयम् इति समासः इति कथयति। षष्ठीसमासः, षष्ठीसमासः अस्माभिः समासप्रकरणे पठिष्यते, एवं खलु। षष्ठी इत्येव सूत्रं वर्तते, तेन सूत्रेण षष्ठीसमासः विधीयते, खलु। तर्हि मुनीनां त्रयं, मुनित्रयं, तत्र मुनीनाम् इत्यस्य मूलप्रातिपदिकं मुनि, त्रयम् इत्यस्य त्रय अनयोः मेलनं भवति, समासः भवति, मुनित्रय इति शब्दः भवति। ततः सु इति प्रत्ययः आगच्छति, तस्य स्थाने अमादेशे सति मुनित्रयम् इति प्रयोगः सिद्ध्यति। अग्रे कथयति, त्रयाणां मुनीनां समुदायः इति यावत्, नाम मुनित्रयम् इत्यस्य आहत्य कः अर्थः लभ्यते? त्रयाणां मुनीनां समुदायः इति। अतः तत् मुनित्रयं नमस्कृत्य, नाम तस्य कृते नमस्कारं कृत्वा इति। समीचीनं। नमस्कृत्य इति अव्ययपदं भवति, खलु। मङ्गलाचरणे इतः पूर्वम् आरम्भात् अस्माभिः अन्वयानुसारम् इयम् इति पठितं। तत्र इदम् इति मूलशब्दः भवति, तस्य स्त्रीलिङ्गे प्रथमाविभक्तेः एकवचनस्य रूपं तद् भवति, इयम् इति तद्रूपं। वैयाकरणसिद्धान्तकौमुदी इति ईकारान्तशब्दः वर्तते, नदीशब्दवत् रूपाणि भवन्ति। तत्र विरच्यते इति क्रियापदमासीत्, तद्विषये उक्तमेव। इदानीं मुनित्रयम् इत्यस्य विषये उच्यमानं वर्तते। मुनित्रयम् इति तत्र यत्पदं वर्तते तद् अकारान्तं वर्तते, समीचीनं। नपुंसकलिङ्गे च वर्तते तत्। नपुंसकलिङ्गत्वात् तत्र प्रथमाविभक्तेः एकवचनं वर्तते। यदा तु पृथक् पृथक् वदामः तदा तु मुनिः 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 एवमेव। परन्तु अत्र समासानन्तरं मुनित्रयम् इति समाहारवशात् नपुंसकत्वं प्राप्नोति। कथं नपुंसकत्वम् इति तु वयम् अग्रे ज्ञास्यामः, यदा समासादिप्रकरणेषु गत्वा लिङ्गव्यवस्थां पठिष्यामः तत्र। तर्हि कः अर्थः उक्तः? त्रयाणां मुनीनां समुदायः इति यावत्। त्रयः मुनयः अस्माभिः ज्ञायन्ते, व्याकरणपरिपाट्यां प्रसिद्धाः त्रयः मुनयः। प्रथमः पाणिनिः, द्वितीयः कात्यायनः अथवा वररुचिः, तृतीयः पतञ्जलिः इति। समीचीनम्। इतः अग्रे केचन ये विचाराः उच्यमानाः सन्ति व्याख्यात्रा, प्रायशः अग्रिमविद्यमानासु 8 अथवा 10 पङ्क्तिषु सः विचारः किञ्चित् उद्ग्रन्थस्थः भवन्ति। ये तु सामान्यतया कौमुद्यादिकं पठित्वा अस्य ग्रन्थस्य एतं पाठं शृण्वन्तः सन्ति, ते अग्रिमं विचारं यावच्छक्यम् अवगन्तुं प्रयासं कुर्वन्तु, अथवा तत्र एवमेवमपि विचाराः भवन्ति, अग्रिमाः अपि विचाराः केचन भवन्ति, तेषां श्रवणमात्रं कुर्वन्तु। इतः अग्रे यदि अवगमनं नापि भविष्यति तर्हि अपि चिन्ता नास्ति। कुतः? यतः एतत् सम्बद्धाः विषयाः भवद्भिः अग्रे पठनीयाः वर्तन्ते, ते आगमिष्यन्ति, नूनम् आगमिष्यन्ति, भवन्तः सर्वेषामपि येषां विषयाणाम् अग्रे स्पष्टतां करिष्यन्ति। मुनित्रयं नमस्कृत्य, अर्थात् त्रयः मुनयः ये सन्ति तेषां कृते नमस्कारं कृत्वा, एतावान् विषयः तु अस्माकं बुद्धौ स्पष्टः अस्ति, तत्र तु नास्ति संशयः।
अग्रे किञ्चित् कथयन् अस्ति, तं विचारं शृण्वन्तु। ये च तत्र किञ्चित् कौमुद्यादिग्रन्थानां मूलस्य ज्ञानम् आवहन्ति, ते तु एतान् अग्रिमान् विचारान् अवगन्तुमपि शक्नुयुः। अस्तु, किं कथयति अत्र त्रिशब्दस्य मुनिशब्दम् अनपेक्ष्यैव समुदाये अन्वयात् नास्ति असामर्थ्यम् इति। ततः अपि पूर्वं पङ्क्तिः अस्ति खलु, यद्यपि इत्यतः अहं द्वित्राः पङ्क्तिः त्यक्त्वा अग्रे एव गतवान्। त्रयाणां मुनीनां समुदायः इति यावत् इत्युक्तं खलु व्याख्यायां पूर्वं। ततः अग्रे किं वदन् अस्ति तत् पश्यन्तु। यद्यपि मुनिशब्दस्य त्रिशब्दस्य च अभेदान्वये, त्रिशब्दस्य मुनिशब्दसापेक्षत्वात्, नाम मुनयः कति सन्ति? त्रयः वर्तन्ते। त्रयः के वर्तन्ते? मुनयः वर्तन्ते, एवं खलु। अतः मुनिशब्दस्य अत्र त्रिशब्देन सह सम्बन्धः यः वर्तते, सम्बन्धो नाम अन्वयः यः वर्तते, सः अभेदेन वर्तते, भेदेन नास्ति। नाम उभयोः कश्चन भेदः नास्ति। त्रयः के सन्ति? मुनयः सन्ति। मुनयः एव कति सन्ति? त्रयः सन्ति, एवं खलु। त्रिसङ्ख्या परिच्छिन्नाः एते मुनयः वर्तन्ते। अतः अनयोः मध्ये अभेदः वर्तते, भेदः नास्ति इति कृत्वा कथयति अभेदान्वये त्रिशब्दस्य मुनिशब्दसापेक्षत्वात्। तर्हि त्रिशब्दः यः वर्तते सः मुनिशब्दस्य अपेक्षां करोति, नाम मुनिशब्दसापेक्षत्वं त्रिशब्दस्य वर्तते। कुतः? अभेदवशात्। मुनिशब्दसापेक्षत्वात् असामर्थ्यात् तद्धित अनुपपत्तिः, नाम मुनिशब्दसापेक्षत्वात् कस्य? त्रिशब्दस्य मुनिशब्दसापेक्षत्वात् असामर्थ्यात् प्रकृते तद्धितानुत्पत्तिः जायते। नाम तद्धितस्य अत्र उत्पत्तिः नास्ति। तद्धितप्रत्ययः कः कृतः? अयच् इति कृतः। सः कस्य स्थाने? तयपः स्थाने। वस्तु विधायकं सूत्रं किम् अत्र? तद्धितप्रत्ययविधायकं सूत्रं प्रकृते वर्तते तयप्, संख्याया अवयवे तयप्। तस्य सः अपि तदा एव भवति यदा तत्र सामर्थ्यं भवति। सामर्थ्ये सत्येव समर्थः पदविधिः इति अग्रे सूत्रं पठिष्यते। तत्र सामर्थ्यस्यापि परिचयः भविष्यति। अत्र परस्परं नाम त्रिशब्दस्य तत्र मुनिशब्दसापेक्षत्वं वर्तते। अतः त्रिशब्दस्य मुनिशब्दसापेक्षत्वं यदि अस्ति तर्हि त्रिशब्दः इदानीं शुद्धतया संख्यात्वं न भजते। संख्याशब्दत्वं त्रिशब्दस्य नास्ति। संख्याशब्दत्वं त्रिशब्दस्य यदि नास्ति तर्हि संख्याया अवयवे तयप् इत्यनेन सूत्रेण अत्र तयप् प्रत्ययः अपि न भवितुम् अर्हति। कुतः? सामर्थ्यं नास्ति। संख्याशब्दादेव तयप् भवतु। तत्र शब्दः यदा भवति कश्चन, तस्मादेव तयप् प्रत्ययः भवति। प्रकृते तु त्रिशब्दस्य संख्यात्वं भग्नं। कुतः? त्रिशब्दस्य मुनिशब्दसापेक्षत्वं वर्तते। समासः कृतः अस्ति खलु, समासविवक्षा अत्र वर्तते खलु। अतः एवम् असामर्थ्ये सति अत्र तद्धितप्रत्ययोत्पत्तिः न स्यात्। यतः तद्धितोत्पत्त्यर्थम् अपि सामर्थ्यम् अपेक्षितं, समर्थः पदविधिः इति वक्ष्यमाणनियमानुसारेण। यदि तु स्वतन्त्रः त्रिशब्दः अस्ति तस्मात् तु तयप् प्रत्ययं तयपः च अयजादेशं कर्तुं नास्ति आपत्तिः। तत्र तु तयप् प्रत्ययः भवितुम् अर्हति, क्लेशः एव नास्ति। परन्तु प्रकृते त्रिशब्दस्य मुनिशब्दसापेक्षत्वं खलु सम्पन्नम्। अतः त्रिशब्दः इदानीं स्वातन्त्र्येण स्वकीयं पृथक् अस्तित्वं नार्हति इति कृत्वा तदेव असामर्थ्यं प्रकृते वर्तते। अतः एतद् असामर्थ्यं पुरस्कृत्य तत्र तद्धितप्रत्ययः नोत्पद्येत इति शङ्क्यते इति पूर्वपक्षः उपस्थाप्यते। समीचीनं। कथयति अग्रे तथापि, नाम सत्यं तथापि एतादृशी समस्या अत्र भवता प्रकटिता उचिता एव, सम्यगेव भवता शङ्कितं। परन्तु अत्र उपायः अस्ति। कः उपायः अस्ति तत् कथयति अग्रे। तथापि त्रयः अवयवाः अस्य समुदायस्य त्रयम् इति प्रथमं व्युत्पाद्यं। समाधानकर्ता कथयन् अस्ति, कः वदति भवान् तत्र
शब्देन सह त्रिशब्दस्य समासं करोतु ततः परम् अत्र तयपं करोतु, को वा वदति? तथा मा करोतु। आदौ पार्थक्येन त्रयमिति यत् पदं वर्तते तस्यैव निर्माणं करोतु आदौ। अतः कथयति त्रयः अवयवाः अस्य समुदायस्य इति त्रयम् इति प्रथमतया व्युत्पाद्यम् इति प्रथमतया तत्र पदस्य निर्माणं कर्तव्यं। त्रयम् इत्यत्र विद्यमानस्य त्रय इत्यस्य शब्दस्य एव प्रथमतया निर्माणं करोतु, एवं खलु। कथयति अत्र त्रिशब्दस्य मुनिशब्दम् अनपेक्ष्यैव, यदा यदा प्रथमतया त्वया व्युत्पाद्यमानम् अस्ति त्रयम् इति पदम्, अतः त्रिशब्दस्य मुनिशब्दम् अनपेक्ष्यैव समुदाये अन्वया नास्ति असामर्थ्यम् इति। अतः प्रकृते त्रिशब्दः यः वर्तते, यदा पृथक्तया त्रयम् इति पदम् अस्माभिः निर्मीयमाणं वर्तते, तस्मिन् समये मुनिशब्दम् अनपेक्ष्यैव, मुनिशब्दस्य अपेक्षाम् अकृत्वैव समुदाये अन्वयात्, नाम तर्हि त्रिशब्दस्य समुदाये अन्वयः भवति। यश्च अपेक्षितः वर्तते अर्थः कस्य कृते? संख्याया अवयवे तयप् इत्यस्य कृते। अतः असामर्थ्यं नायाति। अतः सामर्थ्यात् इदमेव च सामर्थ्यं संख्याया अवयवे तयप् इत्यस्य सूत्रस्य कृते खलु अपेक्षितं वर्तते। अतः एतादृशसामर्थ्ये सति तत्र तयप् प्रत्ययः भवितुम् अर्हति, तद्धितप्रत्ययः तयप् इति भवितुम् अर्हति। ततः परं तस्य स्थाने अयजादेशं कर्तुमपि यः कोऽपि क्लेशः नास्ति, एवं खलु। कथयति ततः मुनीनां त्रयम् इति मुनिशब्दः समुदाये अन्वेति इति। तदनन्तरं तत्र समासविवक्षा कर्तव्या। मुनीनां त्रयं इति विग्रहे मुनिशब्दः यः वर्तते सः समुदाये अन्वेति। समुदायः कः वर्तते? त्रयम् इत्याख्यः समुदायः वर्तते। तर्हि त्रित्वसङ्ख्या परिच्छिन्नः यः समुदायः वर्तते, यः त्रयम् इति शब्दे अन्तर्भवति अथवा त्रयम् इति पदे अन्तर्भवति, तत्र मुनिशब्दः अन्वेति। ततः परं तस्य अन्वयः अस्माभिः स्थापनीयः, अन्वयः कर्तव्यः। तस्य प्रत्ययार्थतया प्रधानत्वात्, तस्य कस्य? समुदायस्य। तत्र प्रत्ययार्थतायाः प्राधान्यं वर्तते। नाम प्रत्ययः कः विहितः? तयप् विहितः, स च संख्यायाः अवयवार्थे विहितः वर्तते, एवं खलु। अतः एवं रीत्या तत्र समासे सति दोषः नास्ति, अपि च तद्धितप्रत्ययः अपि अत्र तयप् युक्त्या सम्भवति इति। समीचीनम्। अग्रे कथयति न तु मुनिशब्दस्य त्रयशब्द एकदेशभूतत्रिशब्देन अभेदान्वयः। एवमपि उक्ते सति तत्र मुनीनां त्रयम् इति यदि उच्यते, ततः परं समासः क्रियते, तर्हि तत्र मुनिशब्दः यः वर्तते तस्य मुनिशब्दस्य त्रयशब्दैकदेशभूतत्रिशब्देन, त्रय इति शब्दस्य एकदेशः कः वर्तते, नाम तस्य एकः भागः कः वर्तते इति चेत् त्रि इति अस्ति। अतः तेन त्रिशब्देन अभेदेन अन्वयः, अभेदान्वयः नाम तेन त्रिशब्देन सह तस्य अभेदान्वयस्तु तथापि तिष्ठति एव इति पूर्वपक्षी पुनः वदति। तर्हि त्रय इत्यत्र तस्य एकदेशस्य त्रिशब्देन सह यदि अभेदेन अन्वयः जातः, पुनः सः एव असामर्थ्यस्य तत्र क्लेशः। पुनः असामर्थ्यं यदि स्यात्, पुनः तत्र तद्धितप्रत्ययस्य असङ्गतिः स्यात् इति चेत् तथा न वक्तव्यं। कुतः न वक्तव्यम् इति चेत् अग्रे कथयति पदार्थः पदार्थेन अन्वेति न तु तदेकदेशेन। नाम कश्चन एकः पदार्थः अथवा पदम् इति वा सरलभाषया कथयन्तु, पदस्य अर्थः पदार्थः, पदार्थेन अन्वेति, सः पदार्थेन एव अन्वेति। अत्र मुनीनां त्रयम् इत्यत्र मुनीनाम् इत्यत्र विद्यमानः मुनिः इति पदार्थः, मुनिरूपः पदार्थः पदार्थेन एव त्रय इति समुदायवाचकेन शब्देन सह एव अन्वेति, न तु तदेकदेशेन। तस्य एकदेशः यः वर्तते तद् त्रि इति, तेन सह नान्वेति इति न्यायात्। एषः च न्यायः तत्र ऋषिसम्मतः एव वर्तते, उद्ग्रन्थेषु पठ्यते, विशिष्य तर्कग्रन्थेषु एषः न्यायः पठ्यते। तत्रापि व्युत्पत्तिवादादिग्रन्थेषु एतं न्यायं पुरस्कृत्य पर्याप्ता चर्चा कृता वर्तते। ततश्च
अग्रे कथयति। इदानीम् इतः परं किञ्चित् मीमांसाशास्त्रस्य निदर्शनं पुरस्कृत्य मुनित्रयमिति शब्दे विचारणं कुर्वन्नस्ति। तत्रापि यावच्छक्यं श्रवणं कुर्वन्तु। अयं कश्चन विचारः व्याख्यात्रा विचारितः वर्तते, तत् शृण्वन्तु, यावच्छक्यम् अवगच्छामः, अन्यथा अग्रे गच्छामः। किं कथयति? ततश्च मुनिशब्दत्रिशब्दयोः, नाम यः मुनिशब्दः वर्तते, त्रिशब्दः च यः वर्तते, परस्परवार्ता अनभिज्ञयोः एव, नाम तौ मुनिशब्दः त्रिशब्दश्च परस्परवार्ता अनभिज्ञौ वर्तेते। नाम अभिप्रायः एषः वर्तते, नाम परस्परं तेषां तत्र अभेदान्वयः नास्ति इति कृत्वा वार्तानभिज्ञयोः एव शब्दमर्यादया, नाम शब्दानां मर्यादाद्वारा समुदाये अन्वये सति, नाम मुनिशब्दस्य समुदाये त्रय इति समुदाये अन्वये सति पश्चात् सङ्ख्यायाः, ततः पश्चात् या सङ्ख्या वर्तते 3 इति, परिच्छेदकत्वस्वभावतया, सङ्ख्यायाः परिच्छेदकत्वं भवति, सङ्ख्या परिच्छेदिका भवति, यस्य पदार्थस्य गणना क्रियते सः पदार्थः परिच्छेद्यः भवति। अतः परिच्छेदकस्वभावतया त्रित्वस्य, नाम ते त्रयः सन्ति इति कृत्वा तादृशं त्रित्वं यद् सङ्ख्यया विवक्ष्यते, त्रित्वस्य परिच्छेद्यपर्यालोचनायां, तत्र परिच्छेद्यं किं वर्तते? त्रित्वं वर्तते। अतः तादृशपर्यालोचनायां, नाम तादृश आलोचनायां सन्निहितपदान्तरोपस्थित्वात्, अन्यत् पदं यत् तत्र उपस्थितं भवति मुनि इत्यादिकं, परिस्थित्वात् मुनयः एव परिच्छेद्यतया सम्बध्यन्ते। नाम ये त्रयः मुनयः वर्तन्ते ते एव मुनयः तत्र परिच्छेदिकया सङ्ख्यया परिच्छेद्यत्वेन सम्बध्यन्ते इति। त्रयाणां मुनीनां समुदायः इति अर्थः आहत्य अवगतः भवति इत्यर्थः। सोऽयं पार्ष्ठिकान्वयोरुणाधिकरणः इति कश्चन न्यायः। पार्श्विकान् किमुक्तं? पार्ष्ठिकान्वयोरुणाधिकरणन्यायविदां सुगमः इत्यलं विस्तरेण। तत्र पूर्वमीमांसायाः सूत्रसन्दर्भमपि ददाति। तत्र तृतीयाध्यायः वर्तते, प्रथमः पादः वर्तते, तस्य चतुर्थे सूत्रे अयं न्यायः क्वचित् चर्च्यते। कः? पार्ष्ठिकान्वयोरुणाधिकरणन्यायः। अतः ये तद् न्यायविदः सन्ति, तं न्यायं ये जानन्ति, ते मीमांसायाः पूर्वमीमांसायाः तन्न्याय वशात् अथवा तन्न्यायं पुरस्कृत्य अपि मुनित्रयम् इत्यत्र अर्थसङ्गतिम् अपि च असामर्थ्यस्य निवारणं तद्धितप्रत्ययस्य उत्पत्ति चारितार्थ्यञ्च ते इतोपि सुगमतया जानन्ति मीमांसायाः अध्येतारः इति। कुतः इदम् उत्पादितवान् इति चेत्, आनीतवान् अत्र मीमांसाप्रसङ्गं चेत्, तद्विषये किञ्चित् वदामि। अयं वासुदेवदीक्षितमहोदयः उत्तमः मीमांसकः अपि आसीत्। अनेकस्मिन् शास्त्रे गतिमान् सन् मीमांसाशास्त्रे अपि व्याकरणशास्त्रवदेव एषः गतिम् आवहति स्म। अतः मध्ये मध्ये तत्र एषः मीमांसाशास्त्रस्य अपि निदर्शनानि उद्धरणानि यच्छन् भवति। अस्तु, अस्माकं सामर्थ्यम् अस्ति, यदा वयं मीमांसाशास्त्रं पठामः तदा तत्रत्यं विचारम् अवगत्य अत्र आगत्यापि स्पष्टीकरणं कर्तुं शक्नुमः। सद्यः स्पष्टीकरणं न जातं चेदपि तत्र नास्ति क्लेशः। मुनित्रयं नमस्कृत्य, नाम ये त्रयः मुनयः वर्तन्ते तेषां कृते नमस्कारं कृत्वा इति एषः अर्थः तु अस्माकं सरलतया बुद्धौ प्रविष्टः एव स्यात् इति अहं भावयामि। अस्तु, अग्रे व्याख्याता किं कथयन् अस्ति तत् पश्यामः। अग्रे ब्रवीति, मुनित्रयमिति कर्मणि द्वितीया, प्रकृते कर्मणि द्वितीया वर्तते। मुनित्रयमिति कर्मपदं वर्तते। कर्तुरीप्सिततमं कर्म इति एकं सूत्रं वयं पठिष्यामः। क्व कारकप्रकरणे कर्तुः क्रियया
तत्र आप्तुम् अथवा सम्बन्धुम् इष्टतमं कारकं यद्भवति तस्य कर्मसंज्ञा भवति इति अग्रे पठिष्यामः वयम्। अतः मुनित्रयम् इत्यत्र द्वितीया विभक्तिः या वर्तते सा द्वितीया विभक्तिः कर्मणि द्वितीया भवति। समीचीनं। कथयति नमः स्वस्ति स्वाहा इति तु चतुर्थी न। मुनित्रयं नमस्कृत्य इति पदे नमस् इत्यपि पठितं वर्तते। अतः नमस्योगात् अत्र चतुर्थी अपि प्राप्ता भवति। ततः मुनित्रयमिति कर्म वर्तते इति कृत्वा कर्मकारके द्वितीया अपि प्राप्ता भवति। नमस्कृत्य इत्यत्र नमस् इति अव्ययं पठितम्, अतः चतुर्थी अपि प्राप्ता भवति। एवं खलु। कथयति इति चतुर्थी तु न, नाम एतेन सूत्रेण अत्र चतुर्थी विभक्तिः तु न भवति। कुतः? तत्र एकः न्यायः वर्तते, एका परिभाषा वर्तते। तस्याः परिभाषायाः अर्थं स्मारयति। किं? कारकविभक्तेः बलीयस्त्वस्य वक्ष्यमाणत्वात् इति। नाम यत्र, अस्य सामान्येन अर्थं वदामि भवतां कृते, यत्र तावत् युगपत् विभक्तिद्वयं तादृशं प्राप्तं भवति येषु यस्मिन् एका विभक्तिः तत्र कारकविभक्तिः भवति, अपरा च विभक्तिः उपपदविभक्तिः भवति। अत्र कारकविभक्तिविषये उपपदविभक्तिविषये च सामान्येन उच्यते कर्ता कर्म करणं संप्रदानम् अपादानम् अधिकरणम् इत्यादिषु कारकेषु प्रथमा द्वितीया तृतीया चतुर्थी पञ्चमी सप्तमी इत्यादयः याः विभक्तयः विधीयन्ते ताः विभक्तयः उच्यन्ते कारकविभक्तयः। कुतः? यतः कारकेषु ताः विभक्तयः विहिताः भवन्ति। एवं किल। यास्तु विभक्तयः कस्यचित् पदस्य कारणेन उत्पन्नाः भवन्ति, कस्यचित् पदस्य योगे विशेषेण विशेषस्य पदस्य योगे विशिष्टाः काश्चन याः विभक्तयः विहिताः भवन्ति ताः विभक्तयः उपपदविभक्तयः इत्युच्यन्ते। अत्रापि तथैव खलु जातं वर्तते। मुनित्रयमिति कर्म वर्तते। समीचीनम्। अतः कर्मणि द्वितीया विभक्तिः तत्र विहिता वर्तते, प्राप्ता वर्तते, परन्तु सा एव विधीयते। ततः नमस्कृत्य इत्यत्र नमस् इति एकं तादृशं पदं वर्तते यस्य पदस्य योगे तत्र विभक्तिप्रकरणे चतुर्थी उच्यते सूत्रकारेण एव। तत्र नमस्स्वस्ति स्वाहा स्वधालं षड्योगाच्च इति सूत्रं भवति। अतः तेन चतुर्थी उच्यते। तर्हि तत् नमः इति पदस्य योगे विहिता सा चतुर्थी अस्ति। अतः नमः इति तत्र उपपदं भवति। अतः उपपदस्य योगे विहिता सा चतुर्थी विभक्तिः इति कृत्वा एषा चतुर्थी उपपदचतुर्थी भवति। एवं खलु। अतः प्रकृते उपपदविभक्तिः या अस्ति चतुर्थी सापि प्राप्ता, कारकविभक्तिः वर्तते कर्मणि या कर्मकारके या विभक्तिः भवति द्वितीया, सा द्वितीया विभक्तिः अपि प्राप्ता। तर्हि द्वयोः विभक्त्योः प्राप्तयोः कस्याः विभक्तेः अत्र प्रवृत्तिः स्यात् इति चेत् तदर्थम् एका परिभाषा अस्माभिः कारकप्रकरणे पठिष्यते। सा परिभाषा भवति उपपदविभक्तेः कारकविभक्तिर्बलीयसी। नाम यत्र उपपदविभक्तिः अपि प्राप्ता कारकविभक्तिः अपि प्राप्ता तत्र कारकविभक्तिः एव बलवती भवति। नाम सा कारकविभक्तिः उपपदविभक्तिं प्रबाध्य प्रवर्तते इत्यर्थः। अतः प्रकृते कारकविभक्तिः या अस्ति द्वितीया, यतः सा कर्मकारके विधीयमाना अस्ति, तस्याः एव प्रवृत्तिः भवति, न तु उपपदविभक्तेः चतुर्थ्याः प्रवृत्तिः भवति। अतः मुनित्रयम् इति द्वितीया एव उच्यते। मुनित्रयं नमस्कृत्य इत्येव उच्यते, न तु मुनित्रयाय नमस्कृत्य इत्युच्यते। समीचीनम्। इति कश्चन विचारः एतत् सम्बद्धः अपि अत्र उक्तः। विस्तरेण तु चर्चा कारकप्रकरणे भविष्यति। तथापि कश्चन संस्कारः अत्र एतस्य विचारस्य श्रवणेन भवतां बुद्धौ यः भविष्यति सः निश्चयेन क्वचित् अग्रिमेषु प्रकरणेषु फलवान् भवति।
अतः जागरूकतया एकः एकः विषयः अपि बुद्धौ अवधारणीयः। अस्तु, तर्हि इयं वैयाकरणसिद्धान्तकौमुदी विरच्यते मुनित्रयं नमस्कृत्य। तत्र नमस्कृत्य इत्यस्य पदस्य इदानीं करोति व्याख्यानं, कथयति। नमस्कृत्य अग्रे कथयति अञ्जलिशिरः, व्याख्याता कथयति इत्यर्थः मम अभिप्रायः। अस्तु, नमस्कृत्य अर्थात् अञ्जलिशिरः संयोगादिव्यापारेण तोषयित्वा इत्यर्थः। एवं खलु? नमस्कारः कथं क्रियते? वयं हस्तयोः अञ्जलिं निर्मामः, अर्थात् करबन्धनं कुर्मः खलु, करयोजनं कुर्मः, एवं स्ववक्षसः पुरतः योजयित्वा खलु नमस्कारं कुर्मः। हस्तौ योजयित्वा, मिथः करतलौ योजयित्वा नमस्कारं कुर्मः। अतः कथयति अञ्जलिशिरः संयोगादिव्यापारेण, नाम तत्र अञ्जलि अपि निर्मीयते हस्ताभ्यां, पुनः यः अस्माकं यत् शिरः वर्तते तस्य शिरसः अपि संयोगं कुर्मः। कस्यचित् नमस्कारं कुर्मः, तस्य पुरतः गत्वा शिरसः स्पर्शं तस्य चरणेन सह कुर्मः, अथवा तस्य पुरतः शिरम् अवनतं कुर्मः। अतः तादृश अञ्जलिशिरसंयोगादिव्यापारेण, नाम अञ्जलिशिरसंयोगादिक्रिया या वर्तते, व्यापारः नाम क्रिया, क्रिया या वर्तते, तया क्रियया तोषयित्वा इत्यर्थः। तोषयित्वा नाम तोषं जनयित्वा, तोषं कृत्वा इत्यर्थः। इति अर्थः वर्तते कस्य? नमस्कृत्य इत्यस्य। एतावान् अर्थः अपि नावगम्यते यदि, तर्हि नमस्कारं कृत्वा इति तु सामान्येन सर्वैः अपि अवगम्यते। एतावत् भवन्तः तत्र संस्कृतभाषाभाषिणः, संस्कृत ज्ञानवन्तः एतं पाठं शृण्वन्तः सन्ति, अतः अवगमने क्लेशः न स्यात् इति अहं चिन्तयामि। अस्तु, अग्रे कथयति कश्चन विचारः तृच्यमानः वर्तते, श्रोतव्यः, यावत् शक्यम् अवधर्तुं प्रयासः कर्तव्यः, अन्यथा पश्चात् अग्रिमेषु प्रकरणेषु स्पष्टः भविष्यति। कथयति नमस्करोतेः, नाम नमस् उपसर्गपूर्वक करोति इति या क्रिया वर्तते, तस्याः क्रियायाः अञ्जलिशिरस्संयोगादिरूपव्यापारमात्रार्थकत्वे, नाम नमस्करोति इत्यस्य तु कः अर्थः अस्ति? केवलः अञ्जलिशिरस्संयोग, नाम अञ्जलिद्वारा शिरसः च संयोगं कृत्वा इत्यादि, तेन यः तत्र शिरः अवनतता या क्रियते, तादृश संयोगादिरूपव्यापारमात्रार्थकत्वे, नाम तावान् एव अर्थः तस्य भवति। करबन्धनं कृतं, शिरसः अधः अवनमनं कृतं, तावानेव व्यापारः, तावती एव क्रिया जायते, तावत्याः एव क्रियायाः अर्थः नमस्करोति इति क्रियापदेन जायते। अतः तावन्मात्रव्यापारार्थकत्वे कथयति अकर्मकत्वापत्या द्वितीयानुपपत्तेः इति। नाम यदि तावन्तम् एव अर्थं स्वीकुर्मः, कियन्तम् अर्थं? नाम अञ्जलेः संयोगादिरूपव्यापारमात्रार्थम् एव यदि अत्र स्वीकुर्मः, तर्हि तु नमस्करोति इति धातुः अकर्मकः सम्पद्येत। तर्हि तत्र निश्चयेन अध्याहारबलात् तत्र तोषयित्वा इत्यस्य त्वा प्रत्यान्तस्य पदस्य अध्याहारः तत्र कर्तव्यः। ततः एव नमस्करोति इति क्रियायाः तत्र सकर्मकत्वं सम्पद्यते। अतः एव तत्र अर्थकरणसमये उक्तवान् किं? नमस्कृत्य अर्थात् अञ्जलिशिरस्संयोगादिव्यापारेण तोषयित्वा, नाम तस्मिन् तोषं जनयित्वा इति। तोषयित्वा इति तत्र पदाध्याहारद्वारा नमस्करोति इति क्रियायाः केवल अञ्जलिशिरस्संयोगादिरूपः एव अर्थः न भवति, परन्तु अञ्जलिशिरस्संयोगादिरूपव्यापारेण कस्यचित् तोषणं कृत्वा इत्यर्थः भवति। एतादृश अर्थस्वीकारे तु तत्र नमस्करोति इति क्रिया सकर्मकक्रिया सम्पद्यते। ततः तत्सकर्मकयोगे एव मुनित्रयम् इति कर्म अपि युज्यते। ततः तत्र कर्मत्वात् द्वितीया विभक्तिः अपि भवति।
यदि एतादृशः अर्थः तोषयित्वा इति पदान्तरसमभिहारद्वारा अथवा सरलभाषया कथयामि चेत् पदान्तरस्य अध्याहारम् अकृत्वा यदि वयं केवल अञ्जलिशिरसंयोगादिरूपम् एव अर्थं स्वीकुर्मः तर्हि तु नमस्करोति इति यत् क्रियापदं तस्य तु केवलं तर्हि अकर्मकत्वम् एव स्यात्। अकर्मकत्वं यदि स्यात् तर्हि न विद्यते कर्म यस्य सः अकर्मकः धातुः, तर्हि नमस् उपपदपूर्वक कृ धातोः अकर्मकत्वं स्यात्। अकर्मकत्वं यदि स्यात् तर्हि मुनित्रयम् इत्यत्र द्वितीया कथं स्यात्? अत एव उच्यते अत्र अञ्जलिशिरसंयोगादिव्यापारेण तोषयित्वा इति अर्थः स्वीकर्तव्यः। अतः तत्र सकर्मकः एषः धातुः सम्पद्यते अथवा नमस्करोति इति क्रिया सकर्मकक्रिया सम्पद्यते, ततः परं मुनित्रयम् इत्यत्र द्वितीया अपि कर्मणि द्वितीया अपि सम्भवति। कर्मणि द्वितीया इत्याख्येन सूत्रेण एव क्रियते। तत्सूत्रम् अपि द्वितीयाविधायकं सूत्रम् अपि वयं कारकप्रकरणे पठिष्यामः। कर्तुरीप्सिततमं कर्म इत्यादीनि कर्मविधायकानि सूत्राणि अपि अस्माभिः कारकप्रकरणे एव स्फुटीकरिष्यन्ते। समीचीनम्। अग्रे कथयति ननु इत्यतः। तर्हि नमस्कृत्य एतावत्पर्यन्तम् अस्माभिः अन्वयानुसारम् अन्वयं कथम् आरब्धवान् आसीत् व्याख्याता पुनः स्मारयन्नस्मि। इयं वैयाकरणसिद्धान्तकौमुदी मुनित्रयं नमस्कृत्य एवम् आरब्धवान् आसीत्। तर्हि तत्र अन्यः अपि विषयः उक्तः खलु, तदुक्तिः परिभाव्य च इत्यपि विषयः उक्तः अस्ति खलु। सः विषयः एव व्याख्यानाय तत्र अवशिष्टः अस्ति। इदानीं तस्मिन् विषये अग्रे चर्चा करिष्यते। ननु प्राचीनेषु प्रक्रिया सत्यं पुनः कथयामि। ननु प्राचीनेषु प्रक्रियाकौमुद्यादिग्रन्थेषु वैयाकरणसिद्धान्तानां सङ्ग्रहात् तैः एव ग्रन्थैः चरितार्थत्वात् किमनेन ग्रन्थेन इत्युच्यते। एवं खलु। प्रक्रियाकौमुद्यादयः वैयाकरणसिद्धान्तकौमुदी इति ग्रन्थादपि प्राचीनाः केचन ग्रन्थाः वर्तन्ते। अतः तेषु ग्रन्थेषु वैयाकरणसिद्धान्तानां सङ्ग्रहः कृतः वर्तते एव। कथयति वैयाकरणसिद्धान्तानां सङ्ग्रहात् तैः एव ग्रन्थैः, नाम ते कौमुद्याः प्राक्तनाः ग्रन्थाः वर्तन्ते, तैः एव ग्रन्थैः चरितार्थत्वात्, नाम तेषां ग्रन्थानां चारितार्थ्यं नाम सङ्गतिः अस्ति एव खलु। तैः ग्रन्थैरेव तत्र मुनित्रयस्य अभिप्रायः स्फुटः भविष्यति। कुतः? तत्रापि वैयाकरणानाम् एव सिद्धान्ताः खलु उक्ताः वर्तन्ते। अतः तैरेव ग्रन्थैः चरितार्थत्वात् किमनेन ग्रन्थेन, तर्हि एतेन ग्रन्थेन किं प्रयोजनं? केन ग्रन्थेन? वैयाकरणसिद्धान्तकौमुदी इत्याख्येन ग्रन्थेन किम् इति कथयति। इत्यतः आह, अतः कथयति। किं कथयति? आह अर्थात् कथयति। आह इति शब्दः ग्रन्थान्तम् आगमिष्यति। एकः शब्दः ननु, अपरः शब्दः आह इत्यादयः शब्दाः आन्तम् आगमिष्यति। ननु इति शब्दः पूर्वपक्षोपस्थापने प्रयुज्यते, अव्ययं तद् भवति। आह इति क्रियापदं वर्तते। कथं क्रियापदं भवति तद्? ब्रूधातुः तत्र भवति। ब्रूय व्यक्तायां वाचि तस्य आह इति क्रियापदस्य विषये वयं ब्रुवः पञ्चानामादित आहो ब्रुवः इति सूत्रपठनसमये अग्रे तिङन्तेषु ज्ञास्यामः, तिङन्तप्रकरणे ज्ञास्यामः। समीचीनम्। अतः आह नाम कथयति इत्यर्थः। समीचीनम्। इत्यतः आह किमाह? तदुक्तिः परिभाव्य च इति। समीचीनम्। तत्र कथयति तदुक्तिः इत्यस्य विग्रहम् आदौ प्रदर्शयति। कथं प्रदर्शयति? तस्य मुनित्रयस्य उक्तयः तदुक्तयः। एवं किल?
ताः उक्तयः कथम् इति कथयति अग्रे सूत्रवार्तिकभाष्यात्मकग्रन्थरूपा वाक्यावलयः इति नाम सूत्ररूपेण ताः उक्तयः वर्तन्ते सूत्रकारेण अष्टाध्याय्यां सूत्ररूपेण पठिताः ताः उक्तयः न केवलम् अष्टाध्यायी ग्रन्थस्था एव उक्तयः अत्र ग्राह्याः अपि तु पाणिनीयपञ्चाङ्गं यत् प्रसिद्धं वर्तते शिक्षा पाणिनीयशिक्षा पाणिनीय अष्टाध्यायी पाणिनीय अष्टाध्यायी सूत्रपाठः गणपाठः पाणिनीयलिङ्गानुशासनम् एते पञ्चप्रसिद्धाः गणाः वर्तन्ते एवं खलु अतः तस्य मुनित्रस्य उक्तयः याः वर्तन्ते पाणिनेः सूत्राणि महर्षि कात्यायनस्य अथवा वररुचेः वार्तिकानि अपि च महाभाष्यकारस्य तत्र महाभाष्यग्रन्थः इति महाभाष्यात्मकग्रन्थ सूत्रवार्तिकभाष्यात्मकग्रन्थरूपवाक्यावलयः ग्रन्थरूपवाक्यानाम् आवलयः नाम पङ्क्तयः एव अत्र उक्तिशब्देन गृहीताः वर्तन्ते ताः परिभाव्य ताः नाम काः उक्तीः परिभाव्य उक्तिः उक्ती उक्तयः द्वितीया विभक्तिः कथम् उक्तिम् उक्ती उक्तीः इति अतः द्वितीया विभक्तेः बहुवचनान्तः अयं शब्दः भवति मतिशब्दवत् रूपाणि भवन्ति ताः परिभाव्य च नाम ताः परिभाव्य च इत्यस्य अर्थम् अग्रे कथयन् सम्यग् आलोच्य च इत्यर्थः तेषां सम्यक् आलोचनां कृत्वा सम्यक् तत्र चिन्तनं कृत्वा सम्यक् पर्यालोडनं कृत्वा इत्यर्थः समीचीनं कथयति अग्रे किं कथयति भूधातोः स्वार्थिकणिजन्ताद्रूपं किं परिभाव्य इति एषः अपि अग्रिमः प्रक्रियाविषयः वर्तते ये तावत् लघुसिद्धान्तकौमुदीं पठित्वा शृण्वन्तः सन्ति ते तु निश्चयेन अवगन्तुं शक्नुवन्ति तेषां तु अत्र क्लेशः नास्ति किं भूधातोः स्वार्थिकणिजन्तात् नाम स्वार्थे णिच् प्रत्ययः भवति स्वार्थे णिच् प्रत्ययः एकस्मिन्नेव ग्रन्थे भवति सः ग्रन्थः कः एकस्मिन्नेव क्षन्तव्यः एकस्मिन्नेव गणे भवति सः गणः कः सः गणः चुरादिगणः तर्हि प्रकृते भूधातोः स्वार्थिकणिजन्तप्रयोगः क्रियते तस्मात् स्वार्थिकणिजन्तात् अयं प्रयोगः सिद्ध्यति कः परिभाव्य परि उपसर्गपूर्वक भूधातोः णिच् प्रत्यये धातोः उकारस्य औ इति रूपेण वृद्धिः आवादेशः परिभावी इति नामधातुः सिद्धः भवति तस्मात् नामधातोः तत्र परि उपसर्गपूर्वक भावी इति धातोः तत्र क्त्वा प्रत्ययः भवति क्त्वास्थाने लेप भवति णिच् यः भवति इकाररूपेण श्रूयमाणः तस्य लोपः भवति लभ्यते किं परिभाव्य इति लभ्यते ल्यबन्तः प्रयोगः एषः तत्र भूधातोः स्वार्थिकात् णिच् प्रत्ययः वर्तते णिजन्तः अयं प्रयोगः वर्तते इत्यर्थः अग्रे कथयति चुरादौ हि भुवः अवकल्कने इति कश्चन धातुः पठितः क्व चुरादिगणे भुवः अवकल्कने अवकल्कनं नाम चिन्तनम् इति अग्रे वदति अधुनैव वदिष्यति नाम भुवः अवकल्कने इत्यत्र ण्यन्तभूधातोः नाम णिजन्तः यः भूधातुः वर्तते तस्य चिन्तनार्थकत्वमपि वक्ष्यते मूलकृता एव नाम एतेन ग्रन्थकारेण एव वक्ष्यते नाम चुरादिपठितः यः भूधातुः तस्य अवकल्कनार्थः अपि वक्ष्यते भुवो अवकल्कने इत्यनेन वचनेन भूधातोः चिन्तनार्थकः अपि अर्थः भवति समीचीनं नाम चिन्तनं कृत्वा इत्यर्थः अपि परिभाव्य इत्यस्य भवति इति वक्ष्यते नाम एतस्य वचनं करिष्यते केन मूलकृता एव नाम मूलकृत् यः वर्तते मूलकृत् कः वर्तते भट्टोजिदीक्षितः वर्तते मूलं कृतवान् यः सः मूलकृत् इति भवति मूलकृता एव तत्र वक्ष्यते समीचीनम् अग्रे कथयति न च आदरः अनादरः परिभवः परिभावस्तिरस्क्रिया
इति कोशविरोधः शङ्क्यः। तत्र कोशे अनादरः परिभवः परिभावः तिरस्क्रिया एतादृशः अर्थः तत्र उक्तः वर्तते। परिभावः नाम तिरस्कारः अनादरः। तर्हि कोशे अपि परि उपसर्गपूर्वकपरिभाव इत्यत्र भूधातुः दृश्यमानः वर्तते खलु न वा? अतः तत्र परि उपसर्गपूर्वकभूधातुः यः अत्र प्रयुक्तः वर्तते परिभाव्य इत्यत्र, तत्रापि तिरस्कारः एव अर्थः कुतः न स्यात्? नाम एतादृशः कोशगतः विरोधः न शङ्क्यः। नाम तत्र सूत्रे तु भुवो अवकल्कने इत्युक्तं, चुरादिगणे तु भुवो अवकल्कने इत्युक्तं, नाम भूधातुः तत्र चिन्तनार्थपरकः अपि भवति। कोशे तत्र परि उपसर्गपूर्वकभूधातुद्वारा घञ्प्रत्ययं कृत्वा परिभावः इति यः प्रयोगः सिद्धः वर्तते तत्र तु अर्थः वर्तते विरोधार्थः। अतः तत्र विरोधः अस्ति। तर्हि वयं कमर्थं स्वीकुर्मः? परिभावः इत्यस्य परि उपसर्गपूर्वकभूधातोः णिजन्तस्य चिन्तनार्थं स्वीकुर्मः वा, अथवा कोशम् अनुसृत्य परिभावः इत्यस्य अनादरः अथवा तिरस्कारः इति अर्थं स्वीकुर्मः? अतः अयं परस्परं विरोधः जायते खलु व्याकरणशास्त्रस्य कोशस्य च मध्ये। नाम एतादृशः विरोधः न शङ्क्यः। तत्र कुतः न शङ्क्यः? तत्र अग्रे समाधानं वक्ष्यति। तत् समाधानं वयम् अग्रिमे पाठे पठिष्यामः। एतावता तत्र अद्यतनपाठः अत्रैव अस्माभिः उपसंह्रियते। तत्र एतावन्तं पठितं विचारं भवन्तः बुद्धौ स्थापयन्ति चेत् अग्रिमः विचारः स्पष्टः भविष्यति। अद्यतनः अन्तिमः पूर्वपक्षः अपि बुद्धौ स्थापनीयः। परिभाव्य इत्यस्य चिन्तनार्थो वा अर्थः वा? कोशः कथयति तिरस्कारार्थः, चुरादिगणे उक्तमस्ति परि उपसर्गपूर्वकभूधातुः चिन्तनार्थः। तर्हि अयं विरोधः खलु? कः च अर्थः स्वीकर्तव्यः? कथं च अत्र विरोधे सङ्गतिः कर्तव्यः? एतावतः विचारान् बुद्धौ स्थापयन्तु। श्वः अथवा अग्रिमपाठे वयम् अस्य स्पष्टीकरणं कुर्मः। तर्हि अद्यापि अस्माकम् अस्मिन् संज्ञाप्रकरणस्य द्वितीयपाठे तत्र मङ्गलाचरणपर्कः एव विचारः जातः। श्वः अपि अयं विचारः प्रवर्त्स्यति इति कृत्वा अद्यतनपाठाय वयम् अत्रैव विरामं दद्मः। भवतु मङ्गलं। मुनित्रयं नमस्कृत्य परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः।